ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः। अथ अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। मोक्षसंन्यासयोगः। अर्जुन उवाच। अर्जुन उवाच सन्न्यासस्य महाबाहो। सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश। त्यागस्य च हृषीकेश। पृथक् केशिनिषूदन। पृथक् केशिनिषूदन। श्रीभगवानुवाच। श्रीभगवानुवाच काम्यानां कर्मणां न्यासम्। काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः। सन्न्यासं कवयो विदुः। सर्वकर्मफलत्यागम्। सर्वकर्मफलत्यागम् प्राहुस्त्यागं विचक्षणाः। प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः। कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म। यज्ञदानतपः कर्म न त्याज्यमिति चापरे। न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपः कर्म। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च। सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ। कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासः। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते। कर्मणो नोपपद्यते। मोहात्तस्य परित्यागः। मोहात्तस्य परित्यागः तामसः परिकीर्तितः।
तामसः परिकीर्तितः दुःखमित्येव यत्कर्म दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् कायक्लेशभयात् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत नैव त्यागफलं लभेत कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्यकुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः